वेदांत शास्त्रेण किंचित संबद्धं व्याकरणशास्त्र संबंधी विषयविद्या मया व्याख्यानं प्रयुज्यते। तत्र अथातो ब्रह्मजिज्ञासा इति प्रामाण्यसूत्रं तत्र अथ अपः इति पदार्थ विवेचनं प्रयोगपादयति पूर्वविचारः अनन्तरं ब्रह्मजिज्ञासा तद विचारप्रारम्भे प्रयोगपादयति ब्रह्म इति कर्मणि षष्ठी इति एकं प्रथमः वाक्यं ब्रह्म इति कर्मणि षष्ठी किमर्थं ब्रह्म इति कर्मणि षष्ठी इत्यनेन अस्माभिः ब्रह्मः इति कर्मणि षष्ठी ब्रह्मः ब्रह्मजिज्ञासा समासो षष्ठी समासो भवति ब्रह्मजिज्ञासा इति मुख्यं भवति ज्ञायते। किमर्थं ब्रह्म इति कर्मणि षष्ठी एतैः किमर्थं कृतम् इत्युक्ते प्राचीनाचार्यैः अन्यथा व्याख्यानं कुर्वन्ति मास्तु सूचनाय भगवत्पादैः एकं कृतं तर्हि ब्रह्मजिज्ञासा इति चतुर्थ्यवेदसमासः इति कैसे उक्तम् चतुर्थ्यवेदसमासः इति वस्तुतः कथं भवति तत्र चतुर्थ्यवेदसमासे प्रकृतिभावः अपेक्षितः इदानीं ब्रह्मज्ञानस्य प्रकृतिभावः चतुर्थीसमासः वैदिकः इति सूचितः भवतु श्रेष्ठशक्तिः वर्तते खलु श्रेष्ठशक्तिसमासः वर्तनीयः इदानीं सम्बद्धे ब्रह्म सम्बद्धि जिज्ञासा ब्रह्म सम्बद्धि जिज्ञासा इत्यनेन स्वीकारे कः इत्युक्ते कः तेषाम् अभिप्रायः ब्रह्मणः इति कर्मशक्तिः स्वीक्रियेत तदा जिज्ञासा केवलं जिज्ञासा विचारः स्वीक्रियते ब्रह्ममात्रविषयकविचारः प्रतिज्ञायाः स्यात् अत्र सूत्रे अत्र शास्त्रे ब्रह्म अन्येषां सर्वेषां वेदान्तवाक्यानां अन्वयः ब्रह्म विषयक जिज्ञासा इत्येव भवति आगच्छति कथं वक्तुं शक्यते अहं ब्रह्मविषये जिज्ञासा चेत् ब्रह्मोपचारेव लभ्यते ब्रह्माश्रितः एके विषयः उच्चार्यते अविरोधः इतरैः सह अविरोधः ब्रह्मणि साधनं अध्याये मात्रं ब्रह्मचार्यस्य फलम् अस्य सर्वस्य प्रतिज्ञा बहिर्भूतस्य तस्य सर्वेषाम् अन्तर्भावः कर्तव्यः चेत् श्रेष्ठिः स्वीक्रियते चेत्
ब्रह्मसंहिताः सर्वं सर्वविहितं भवति तेषाम् अभिप्रायः बाबासाहेब कैश्चित् सेवयति इत्युक्ते तदपि न ब्रह्मशक्ति आचार्यैः प्रवृत्तः तदर्थम् आचार्यैः एवम् आक्रमणः इत्युक्ते जिज्ञासा इत्युक्ते आत्मविचारजिज्ञासा ज्ञानं संशयप्राप्तः ज्ञानं स्वतन्त्रतया कर्तुं शक्यते इदानीं मम ज्ञानमस्ति इत्युक्ते ज्ञानं विशेषज्ञानमस्ति विषयाकाङ्क्षा अवश्यं भवति विषयाकाङ्क्षायां नाम आकाङ्क्षा अवश्यं भवति विशेषज्ञानम् इति रूपेण ज्ञानस्य विषयाङ्क्षे निर्विसाकाङ्क्षं वर्तते अतः अयं ज्ञानद्वारा इच्छायाः अपि जिज्ञासा इत्यत्र समाचाररूपाः ज्ञानविषयेपि ज्ञानविषयकम् इदानीं तत्र विषयाकाङ्क्षायां बुद्धिकायां स्वयमुक्तिकायां सत्याम् आविष आकाङ्क्षाम् अपरिपूर्य तस्य पूर्णं कृत्वा अनाकाङ्क्षितस्य सामान्यस्य निरूपणं प्राप्तुम् इति भावनया आचार्यैः शेषे कर्मनिषक्ति इति प्रतिपादनम् आकाङ्क्षिताः बोधनं भवति परन्तु तथा सति शेषस्वीकारे ये अंशाः आगताः ब्रह्माश्रमः अनेक विषयाः अभिज्ञा भवति तदर्थम् अपेक्षः आसीत् प्रधाने परिबुद्धिः तत्सम्बद्धिः सर्वोपदेशः भवति यदा राजासु आगच्छति इत्युक्ते केवलं राजमात्रम् आगच्छति वक्तुं शक्यते वा कुतः ब्रह्म जिज्ञासा इति व्यस्तं कुतो न स्यात् समाधानं नावगतं मया एवम् अवगतं जिज्ञासा किंचित लाइट परीक्षा ब्रह्म जिज्ञासते चेत् सम्भवति
అంగితం ఇంకో మైక్ పెట్టి వైర్ మైక్ పెట్టి ఇంకోటి పెట్టి ప్రాచీన అభిప్రాయ నిరాకరణ సూచనపూర్వకం తగ్గిపోతారు షష్ఠి ద్విధా వర్తతే ప్రతిపదవిధాన షష్ఠి శ్రేష్ఠ షష్ఠి శ్రేష్ఠ షష్ఠి సూత్రేణ ద్విధా షష్ఠి अन्य ही सूत्र है आपको परमाणु होगी दो दर्शक हैं उदार क्या सूत्र है यानी बताते ऐसी सूत्र ही धीयमाना शक्ति भक्ति विधान शक्ति के पादम प्रतिपदम प्रकृतम विधानं विश्वास विधान पादम Raja dan mai itu dia mulai dari itu Brahma
कर्मचार्यस्य सम्यक् कर्मचार्यस्य शब्दः इत्यर्थः इति अर्थः कर्मणि इति शब्दम् उच्चार्य या शक्तिः सा शक्तिः असंस्कृते इति तस्य सूत्रस्य अर्थः कर्मणि शब्दम् उच्चार्य निन्दा शक्तिः उभयप्राप्तौ कर्मणि इति सूत्रं वर्तते उभयप्राप्तौ कर्मणि सूत्रे कर्मणि पदम् उच्चार्य शक्तिः आत्मनिष्ठस्य समासो भवति देव अस्य अर्थः नतु अवासंस्कारित्यादि एवं कर्मे चेत् उच्चकाभ्यां कर्तव्य सूत्रस्य वैलक्षण्यं भवति तथा कर्तव्य उच्चकाभ्यां पश्यतमसमस्ये इति सूत्रार्थं वर्तते अस्य सूत्रस्य समर्थविषयकत्वस्य इति अतः कर्मचार्यसूत्रं तत्र वर्तते तो व्याप्राप्तो कर्मणि इति कर्मचार्यसूत्रं नप्रवर्तते उभयप्राप्तो कर्मणि सूत्रस्य सूत्रेण इति अजातार्थुत्वार्थवाक्योक्तं प्रापि उभयप्राप्तो कर्मणि सूत्रं तदपि उभयप्राप्तो कर्मणि तस्य उभयोः प्राप्तिः यस्मिन् तत् उभयप्राप्ति अवयस्मिन् सह उभयप्राप्तौ इति सति नाम कर्तृकर्मशब्दयोः प्राप्तिनिमित्तं भूते इति सति कर्मण्येव शक्तिः स्यात् इत्यर्थः इदानीं भगवतस्थले कर्तरि भवति चेत् कर्ता अभिहितो भवति कर्म अभिहितो भवति कर्मणि भवति चेत् कर्ता अभिहितो भवति इदानीं सूत्रस्य अर्थः आश्रयो गवां दोहः अदूपेन गवां दोहः इति उदाहरणो आले नेपथ्यः दोहः दोहम् दोहने गावः कर्म भवति अगोपः गोपालक भिन्नः कर्म भवति इदानीं कुटुम्बे योगः अस्ति कृत्वा कर्मकर्मणः सूत्रेण उभयोः षष्ठी प्राप्ता तां बाधित्वा उभयप्राप्तौ कर्मण्येव षष्ठी इति नियमः क्रियते अतः गवां दोहः इत्यस्य कर्मणि षष्ठी जातः कर्तरि अगोपेन इत्यर्थो षष्ठी न जाता कर्तृकर्मणोस्तुतिया तृतीया एव जाता आश्रयो गवां दोहः अगोपेन अत्रापि ब्रह्मजिज्ञासापि एवं ब्रह्मजिज्ञासा ब्रह्म इति कर्म कर्ता कः साधनचतुष्टये सम्पन्नः कर्ता न च साधनचतुष्टये सम्पन्नेन ब्रह्मणः जिज्ञासा कर्तव्या इति एव अर्थः भवति एवं यदा कः क्रियते अत्रापि उभयप्राप्तिः वर्तते जिज्ञासा इति नामार्थेन अतः कर्मण्येव शक्तिः नियमः भवति अत्रापि अतः उभयप्राप्तौ कर्मण्येव शक्तिः वा उभयप्राप्तौ कर्मप्राप्तिः जिज्ञासा इति नामप्रत्ययः तत्र कर्ता कः साधनचतुष्टये सम्पन्नः कर्ता साधनचतुष्टये सम्पन्नेन खलु ब्रह्मजिज्ञासा कर्तव्या तत् सब अनुप्राप्तुं प्रयोगास्मरणवायते अनुप्राप्तुं परन्तु ब्रह्मजिज्ञासा इत्यत्र कर्तापि वर्तते प्रयोगः अप्रयुक्तः इति तु अन्यदेव तत्र वर्तते ब्रह्म इति कर्ता तस्य यदि प्रयुज्यते वर्तते एव न प्रयुज्यते चेत्
Berapa